प्रतिपाद्यं यावत्तु श्रुतिषड्लिङ्गदर्शनेन प्रतिपाद्यः चित्शक्तिविशिष्टः यदा उक्तं चिदचित् स्वप्रकाश निखिल प्रपंच विशिष्ट अद्वितीय स्वभावं सच्चिदानंद स्वरूपम संसार पाश विच्छेद कारणम चिद चिद अर्थांतरम शिवतत्वम परम ब्रह्म इति सिद्धम। तत्र तु स्वात्मा भेदेन विभगमः भवति। सर्वेषामेव शास्त्राणां श्रुतिलिङ्गदर्शनेन अभेदे परमतात्पर्यं वर्तते, किन्तु अस्मिन् श्रीकण्ठ भाष्ये परमेश्वर एव तात्पर्यम्, अतएव परमेश्वर एव प्रतिपाद्यः। तस्य साधकानां संसार भेषजं मनस्समाधान योग्यं किमपि रूपं प्रदर्शयितुम् इदम् अधिकरणम् आरभ्यते। पुरा प्रोक्तं श्रीकण्ठाचार्येण उपनिषदाः उत्तरमीमांसा भवति आराध्य विषयकम्, पूर्वमीमांसा भवति आराधना विषयम्, आराधना विषयकत्वम्। अतएव पूर्वापर मीमांसा द्वयोः अभिसंगतिः शिवतत्त्वस्य निरूपणे और अभ्युपगमे यथावत् वर्तते। तो कश्चित् रूपं कथयति, किमपि रूपं प्रदर्शयितुम् इदम् अधिकरणम् आरभ्यते। कश्चित् रूपं वक्तव्यं परमेश्वरस्य, तत्तु स्वात्माभेदेन यदा श्रौतं सिद्धान्ततः परमेश्वर यादृशः तादृशस्तु सर्वेभ्यः अधिगन्तुं न शक्यते। यादृशाय तादृशाय नमो नमः। तत् केचित्सु महिम्नस्तोत्रस्य सर्वान्ते एवं पठ्यते। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर, यादृशोऽसि महादेव, तादृशाय नमो नमः। किन्तु ये परमेश्वरम् अभ्युपासीनाः, तेभ्यः कश्चित् अहङ्ग्रहोपासीना वा प्रतीकोपासका वा, प्रतीकोपासनायाः कृते कश्चित् नाम कश्चित् रूप इति शास्त्रोक्तं भवितव्यम्। किमपि रूपं प्रदर्शयितुम् इदम् अधिकरणम् आरभ्यते अन्तस्तद्धर्मोपदेशात्। अन्तः नाम आदित्यमण्डलान्तर्गतः पुरुषः, हिरण्यश्मश्रुर्हिरण्यकेशः, आप्रणघात आप्रणगात सर्व एव सुवर्णस्तस्य यथा कप्यासं पुण्डरीकाक्षम् एवम् अक्षिणी पुण्डरीकमेव अक्षिणी इति छन्दोज्ञे श्रूयते अस्य विषयः। तो सगुणस्य ध्यानम् एवं विधा भवति, योषो अंतरादित्ये हिरण्मयः पुरुषः दृश्यते स एव भवति। अस्य विवेचनार्थम् अत्र सूत्रम् अन्तस्तद्धर्मोपदेशात्। यः मन्ये अस्माभिः अधीतम् एव न वा? जी। परमेश्वरस्य साधारत्व उक्ति विशेषण विशिष्ट शरीर संभवाभ्याम संशयम् माह अयम्। पूर्वपक्षम् आह एवं सति अयम् आदित्यान्तरवर्ती हिरण्मय पुरुषः परमेश्वरो देवता विशेषो वा इति संशयः। ये एकवारं पुरा तु प्रोक्तम् विगताधिकरणे, एकस्मिन् अधिकरणे अस्य पूर्वं किमासीत्? नेतरोपपत्तिः। अस्मिन् अधिकरणे नेतरानुपपत्ति इत्यस्मिन् अधिकरणे परमेश्वरस्य कौर्मवचनं तत्र उदाहृतं, यत् कौर्मवचने कश्चित् कः राजा आसीत्? एक स राजा हिरण्य तत्र परमेश्वरम् आराधते स्म सूर्यमण्डलान्तरवर्तिनम्। आदौ हिरण्मयमूर्तिः प्राप्ता, तदनन्तरं सा एव हिरण्मयमूर्तिः, हिरण्यगर्भरूपा मूर्तिः किमभूत्? चतुर्मुख अष्टबाहु पिवाकारेण परिणता। अतएव तस्यैव आदित्यान्तरवर्ती यः पुरुषः स तु परमेश्वरस्य हिरण्मय एव। हिरण्मयः पुरुषः परमेश्वरो देवता विशेषो वा इति संशयः। एवं सति सर्वाधारस्य सर्वगतस्य परमेश्वरस्य आदित्यान्तरवर्तित्वं हिरण्यरूपत्वं च न संभवति। स्वेच्छया रूपांगीकारे त्रिलोचनत्वं नियतं तदिह न विद्यते। पुण्डरीकमेव एवं मोक्षिणी। तत्र परमेश्वरस्य
तत्र चतुर्भुज किं वदति पञ्चवक्त्रं श्रोत्रं पञ्चवक्त्रं त्रिनेत्रम् इत्यादिवत् अन्यत्र प्रसिद्धं रूपम् आदित्यान्तर्वर्ती अस्य नास्ति, आदित्यान्तर्वर्ती हिरण्मयस्य पुरुषस्य नास्ति, अतएव कश्चित् देवताविशेषः परमेश्वरस्य तत् भवितुं न शक्नोति। अग्रे अस्य सर्वान्ते ब्रह्मदृष्टिरुत्कर्षात् इत्यस्मिन् अधिकरणे महता विस्तरेण अस्य प्रसङ्गः आगमिष्यति। एवं सति सर्वाधारस्य सर्वगतस्य परमेश्वरस्य आदित्यान्तरवर्तित्वं हिरण्यरूपत्वं न संभवति, स्वेच्छया रूपाङ्गीकारे त्रिलोचनत्वं नियतं तदिह न विद्यते। पुण्डरीकमिवम् अक्षिणी तत्रादित्यान्तरमण्डलवती पुरुषस्य हिरण्यश्मश्रु हिरण्यकेश आभरणखात् सर्वं सुवर्णः एवं विधं रूपं परमेश्वरस्य सर्वाधारस्य सर्वव्यापिनः परमेश्वरस्य न संभवति इति कृत्वा अत्र ये शंका क्रियते इति लोचनद्वयमेव श्रूयते। अथवा स्वेच्छया गृहीतोऽपि देहः संसारिणामिव परमेश्वरस्यापि सुखदुःखम् उत्पादयेदेव। यदि परमेश्वरः स्वेच्छया यदि किं भवति स्वेच्छा स्वभाव आच्छादनपटु परमेश्वरः स्वयं तिरोधान शक्तिम् अवलम्ब्य आत्मनः स्वभावम् आच्छादयति। आत्मानं तत्र किं करोति स्वभावम् आच तत्र राजभटादिवत् तथा कश्चित् राजभटः शैलूषः रात्रिचर्यां निशाटनं करोति, राजा शिव पदाति इत्यादि साधारण वेशं धृत्वा स राजा तत्र गच्छति। तो यथा स राजा चौरादि बुद्ध्या निगृहीतः सन् राजभटादिभिः स राजा कुट्यते। एकवारं मम कश्चित् मित्रः आसीत्, स एवं युद्धादिषु केनचित् शत्रुपक्षः इति कृत्वा स निगृहीतः, सर्वेभ्यः सैनिकेभ्यः स तु कुट्यितः। पश्चात् इदानीं ज्ञातं कि असौ तु राजपुरुषः अधिकारी आसीत्, तदानीं ते लज्जिताः। किन्तु अत्र राजा यदि स्वभावं परमेश्वरः स्वभावम् आच्छाद्य हिरण्मय पुरुषाकारतां कारं बिभर्ति तर्हि तस्य संसारित्व सुखित्व दुःखित्व कर्तृत्व भोक्तृत्व इत्यादीनि यथावत् वर्तते। तत् परमेश्वरे न संभवति। परमेश्वरस्यापि दुःखम् उत्पादयेदेव स्वेच्छा संबन्धेऽपि पावकस्य दाहकत्वं हि स्वभावः। अतः परमेश्वरस्य शरीर संबन्धो न युक्तः। तस्मादयं कश्चित् देवता विशेष एव। अयं कः? आदित्यमण्डलवर्ती हिरण्यगर्भः कश्चित् देवता विशेष एव, न तो परमेश्वरः इति पूर्वपक्षः। शिवम मणि जी भवते पूर्वपक्षः रोचते उत्तरपक्षः वा सिद्धान्तः वा? क्यों जी शिवम वयं कथं रोचते? पूर्वपक्षः स्यात् तर्हि पूर्वपक्षस्य तदनन्तरम् उत्तरपक्षः भवति। उभयोः नाद्यः नापि द्वितीयः। एवं कारणात् एवं अस्मात् कारणात् तदनन्तरं सिद्धान्त्यते। सिद्धान्तः सर्वान्ते भवति। जी स्वामी जी। न तो पूर्वपक्षः न तो उत्तरपक्षः। अत्र सन्देहः किम्? आदित्यमण्डलान्तरवर्ती पुरुषः कः खलु? साक्षात् परमेश्वर एव, यद्वा कश्चित् देवता विशेषः। अत्र शिवार्गमणिदीपिकाकारः लिखति ननु शरीरस्य न हि व्यापको हिरण्यविकारतया परिच्छिन्ने विग्रहे माति इति भावः। विकारः एवं सति उक्तप्रकारेण संशये सति सर्वाधारत्वमाधारा संभवे सर्वगतत्वं हिरण्मय रूपा संभवे च हेतुः। तत्र परमेश्वर एव इत्यस्य कश्चित् देवता विशेषः इत्यस्य और परमेश्वरस्य निषेधे हेतुः किम्? सर्वाधारत्वम् आधारा संभवे हिरण्यमण्डलान्तरवर्ती पुरुषस्य सर्वाधारत्वानुपपत्ते। यद्यपि वर्तते, यदि विशुद्ध वैदिक प्रक्रिया अस्य य एषोऽन्तरादित्ये पुरुषः हिरण्मयः क्वचित् व्याहृत्यवयवः इति लिखितम्।
भूशिरः भुवः बाहु स्वः पादः एवं आदित्यांतर्गतः पुरुषः भूशिरः भुवः बाहु स्वः पादौ इति त्रिलोकात्मकः पुरुषः आदित्यमण्डलान्तर्वर्ती इति यदि शास्त्रमुखेन कश्चित् जानीयात् चेत् तो तर्हि तु एवं विधा शङ्का नैव उत्पद्यते सम्पूर्णं प्रपञ्चजातम् अस्य लोकेषु एव अन्तर्भूतं न वा जी। तो सर्वात्मकत्वं सर्वाधारत्वं सर्वव्यापकत्वं आदित्यमण्डलान्तरवर्तिनः पुरुषाः न व्यभिचरति तत्र दृश्यत्वं यावत्तु तत्र न अवलोक्यते नोद्यन्तमादित्यमीक्षेत नास्तं गच्छन्तम् चक्षुषा न पश्यते कथं न पश्यते यतो हि आदित्य मण्डलान्तरवर्तिना आदित्येन सूर्येण अनुग्रहीता चक्षुरिन्द्रिय चक्षुंसि रूपं पश्यति अतएव आदित्यं न ईक्षेत नोद्यन्तमादित्यम् ईक्षेत एवं भवति वैदिक प्रक्रियायां तु नास्ति कापि कश्चित् सन्देहः अत्र सन्देहः वर्तते तत्र प्रमाणबलाद् येषाम् अङ्गीकारे तत एव ईश्वरस्यापि शरीरवत्वम् अङ्गीकरणीयम् कथं किन्तु तदधिष्ठानमात्रेण भाव्यम् इति शरीरे अंतर्गततया भाव्यम् इति ननु शरीर अत्र शंका क्रियते परिचिन्ने विग्रहे माति इति भावः नहि व्यापको हिरण्यविकारतया परिचिन्ने विग्रहे माति इति भावः ननु शरीरवतः शरीरवतः सर्वात्मना तस्मिन् शरीरे अंतर्गततया भाव्यम् इति न नियमः हिरण्यगर्भः आपणखाग्रात् तपति सर्वं हिरण्मयः तत्तु श्रुतिवचोभिः एव ज्ञायते हि चक्षुषा तत्र हिरण्यगर्भः पुरुषः द्रष्टुं न शक्यते चक्षुंसि एव विधीयन्ते शास्त्रवचो शास्त्रे हिरण्यगर्भस्य आदित्यमण्डलान्तर्वर्तिनः पुरुषस्य किं रूपं शास्त्रे वर्णितं तथैव भावनीयम् तत्र यद्रूपं वर्तते शृङ् सविता प्राणिप्रसवात् शृङ् प्राणिप्रसवात् स एव सविता भूरादिलोकान् व्याप्नोति तत् सृष्ट्वा और तस्मिन् प्रविष्टः सन् अन्तर्यामितया नियमयति तो एवं यदि शास्त्रमुखेन यदि आदित्यान् मण्डलान्तरवर्ती पुरुषस्य यदि भावना क्रियते तो तर्हि तु नास्ति कापि शङ्का सन्देहावसरः नास्ति कृते संदेहे सति श्रुतिव्याकोपः स्यात् किन्तु तदधिष्ठान शरीरे अंतर्गततया भाव्यम् अंतर्गततया भाव्यम् इति नियमः नास्ति किन्तु तदधिष्ठानमात्रेण भाव्यम् इति शरीरादीनाम् अधिष्ठान रूपेण आदित्यमण्डलान्तर्वर्ती पुरुषः भावनीयः अन्यथा चित्शक्तिव्याप्या जीवानां कायव्यूह परिग्रहः संभव प्रसंगात् जीवानां कायव्यूह परिग्रह असंभव प्रसंगात् चित्शक्ति व्याप्त्या जीवेषु कायव्यूहस्य अपरिग्रहः न संभवति न सिद्ध्यति प्रमाणबलात् तेषां तदङ्गीकारे कायव्यूह अङ्गीकारे तत एव ईश्वरस्यापि शरीरवत्वम् अङ्गीकरणीयम् यदि जीवानां चित्शक्ति व्याप्या जीवानां कायव्यूह परिग्रहः न संभवति इति प्रसंगः स्यात् कथं यदि शरीरे अंतर्गततया ईश्वरः न भाव्यते प्रमाणबलात् तेषां तदङ्गीकारे तत एव ईश्वरस्यापि शरीरवत्वम् अङ्गीकरणीयम् अस्ति हि उमासहायं परमेश्वरं प्रभुं त्रिलोचनं नीलकण्ठं प्रशान्तम् इति तस्यापि शरीरवत्वे प्रमाणम् तत्र उमासहायत्वं त्रिलोचनं नीलकण्ठं रुद्र्यां रुद्रप्रश्ने रुद्राध्याय्यां रुद्रस्य ये केचन ये हिरण्यबाहवे सेनाने दिशाञ्जपतये नमः तत्र कपर्दिने व्युक्तकेशाय सहस्राक्षाय तत्सर्वं सगुणविषयकम् एव साकारविषयम् एव सर्वं वर्तते परमेश्वरः साकाररूपं न धारयेत् इति न केनापि नियमितुं शक्यते तस्य ऐश्वर्यम् एव सङ्कुचितं स्यात् यदि कस्मैचित् प्रभुकल्पम् एवं त्वया न करणीयम् इति कश्चित् तस्य ऐश्वर्यं स्वातन्त्र्यं या स्वातन्त्र्यं
यदि अवच्छेदयेत छेदयेत तो तस्य ऐश्वर्यमेव तावत् पिहितं स्यात्, ऐश्वर्यमेव संकुचितं स्यात्। अतएव कर्तुम् अकर्तुम् अन्यथा कर्तुम् ईश्वरस्य सगुणं साकारं वा रूपं धर्तुम् अपि स्वेच्छया सगुणं साकारं रूपं ग्रहीतुम् अपि सामर्थ्यं यथावत् विद्यते। न च शरीरस्य कर्मज प्रभुं त्रिलोचनं कर्म कर्मजन्यत्वनियमेन कर्मरहितं रहितस्य तदसंभवात्। यदि शंका एवं शंका क्रियते चेत् शरीरादीनां प्राप्तिः तु कर्मणा भवति। कर्मवशात् प्रारब्धं पुष्यति वपुः। शरीरस्यपि शरीरग्रहणम् अपि सुखदुःखादि भोगाय एव, भोगस्य आयतनं भवति स्थूलं शरीरं। तो परमेश्वरस्य परमेश्वरः स्वतः कर्मफलात् कर्मभ्यः परमेश्वरः अतीतः, कर्मणा न लिप्यते। अतएव परमेश्वरस्य शरीरादिग्रहणं न सिद्ध्यति इति चेत् उपासनार्थं मम सहायत्वादि विशिष्ट शरीर कल्पना मात्र परम तदिति वाच्यम्। उपासकानां किं वर्तते? ब्रह्मणः रूप कल्पना। ये संपूर्णं वाक्यं किं वर्तते शर्मा जी? उपासना मेदाने विस्मर्यते मेदाने हाँ विस्मर्यते। जी, उपासकानां कार्यार्थम ब्रह्मणो रूप कल्पना। तो रूप कल्पना अत्र कल्प धातु एवं वर्तते। ब्रह्मा स्वयं रूपादीन उपासकानां ये मंदमध्यादीनाम् उपकाराय ब्रह्मा सगुण साकारं रूपं धृत्वा तेषां यतो हि येषां चित्तवृत्तीनां प्रवाह स्वस्वरूपे सुगरदया स्यात् इति कृत्वा ब्रह्मणः रूपकल्पना भवति। अत्र प्रायतः जनित अजय प्रायतः जना एवं भ्रान्ता भवन्ति यतस्मदादिभिः मनुष्यादिभिः ये साक्षात् परमेश्वरे सर्वाधिष्ठानभूते परमेश्वरे यद्वा जगत्कारणे चित्तांसि समाधातुं न शक्नुवन्ति तेभ्यः एव ब्रह्मणः रूपकल्पना क्रियते। तन्न ब्रह्म एव एतेषां मन्दमध्यानाम् उपकाराय रूपादीन् धारयति विभरति। सत्यम आचार्य। न च शरीरजस्य कर्मण्यत्वनियमेन कर्मरहितस्य तदसंभवः। शरीरस्य ब्रह्मणः कर्मानुपपत्तेः कर्मरहितस्य परमेश्वरस्य शरीरादिग्रहणं न उपपन्नम् इति न वक्तव्यम्। उपासनार्थं मम सहायत्वादि विशिष्ट शरीरकल्पना मात्र परं तत् इति वाच्यम्। कर्माभावे अपि उपासकानाम् अनुग्रहार्थं शरीर परिग्रह संभवात्। अन्यथा संसारिणं यत्किंचित् निर्मातृत्वं कर्माधीनं दृष्टम् इति तस्य प्रपंच निर्मातृत्वस्य अपि असिद्धि प्रसंगात् इत्याशंक्याः स्वेच्छया। अथवा ये वैकल्पिकेन ये विकल्पः श्रुति स्मृति पुराणादिषु यथा आप्तबुद्धिं निदधताम्, यथा सूर्यस्य कश्चित् चक्षुषा तत्र नेत्राभ्यां यदि सूर्यमण्डलान्तरवर्ती पुरुषं वा द्रष्टुम् इच्छेत तन्न शक्यते। शास्त्रेषु सूर्यस्य भगवतः यद्रूपं निर्दिष्टं तदनुरूपं शास्त्रचक्षुषा शास्त्रदृशा यः सूर्यं पश्येत तर्ह्येव दृष्ट्या तु सूर्यं अतीव भ्राजमानं गोलकाकारं पूर्वस्यां दृशि उदयति इत्येव तत्र और पश्चिमदिशि तत्र अस्तमेति इत्येव सूर्यस्य रूपं प्रतीयते। किन्तु पूषन्नेकर्षे यमसूर्य प्राजापत्य व्यूहरश्मीन् समूह तेज तत्सर्वं शास्त्रमुखे नैव सिद्ध्यति। के चक्षुषा प्रत्यक्षं तु सूर्यस्य दर्शनं न भवति, तर्हि शास्त्रे निषिद्धं नोद्यन्तमादित्यमीक्षेत। कर्माभावेऽपि उपासकानुग्रहार्थं शरीर परिग्रह संभवात्। अन्यथा संसारिणामपि कर्माधीनत्वं प्रपंच निर्मातृत्वस्यापि असिद्धि प्रसंगात् इत्याशंक्याः स्वेच्छया त्रिलोचनत्वं नियतम् इति तदभिमत प्रमाणानुसारेण एव इति भावः। त्रिलोचनत्वादिकं तत्र नियतं। त्रिलोचनं तत्र विषमचक्षुषे इत्यस्य शिवदृष्टि इत्यस्मिन् प्रमात्र प्रमाण प्रमेय इति नेत्रत्रयं भवति परमेश्वरस्य।
साधारणानां ये प्रमेयकोटौ अन्तर्भूतानां तु एक एव चक्षुः तद्भवति परिच्छिन्नप्रमात्रत्वं यावत् तेभ्यः परिच्छिन्नप्रमात्रत्वम् एव यावत् तेभ्यः मातुं शक्यते। परमेश्वर एव भवति एभ्यः अस्य एव विषमचक्षुः प्रमात्रप्रमाणप्रमेय इति चक्षुंसि भवन्ति, किन्तु तत्र त्रिनेत्रत्वं त्रिलोचनत्वं नियतम् इति तदभिमतप्रमाणानुसारेणैव इति भावः। तदभिमत येन पुरा अत्र शङ्का विहिता, येन संशयः कृतम् अयमादित्यान्तरवर्ती हिरण्मयपुरुषः परमेश्वरो देवताविशेषो वा त्वया तव सन्दिहानः दृष्ट्या एव परमेश्वरस्य त्रिलोचनत्वात् परमेश्वरः भवति और द्विलोचनत्वात् परमेश्वरः न भवति इति तवैव दुराग्रहः अस्माकं नास्ति इति निकाक्वा इति काक्वा ये अपय्यदीक्षितः एतान् उपालभत। ये तवैव इति सन्देहः त्वदभिमतप्रमाणानुसारेणैव एवं भवति। स्वेच्छया प्रपञ्चसृष्टिशरीरपरिग्रहोऽपि सम्भवति अथवा उत्पादयेतेव। पावकस्य दाहकत्वमिव वस्तुस्वभावप्रयुक्तं शरीरस्य दुःखजनकत्वं दुःखजनकत्वम् ऐच्छिकत्वेऽपि परिहर्तुम् अशक्यम् इत्यर्थः। तस्मादुमासहाय इत्यादिकम् उपासनार्थं कल्पना परं योजनीयं। ज्ञात्वा मुनिर्गच्छति भूतयोनिम् इति वाक्यशेषात् न चेह तथा योजनं संभवति। अथवा ये द्वितीयः वैकल्पिकेन स्वेच्छाग्रहीतोऽपि देहः संसारिणामेव परमेश्वर दुःखम् उत्पादयेतेव। तत्र स्वेच्छाग्रहीत यदा रामादिप्रसङ्गे वाल्मीकि रामायण उत्तररामचरित्रे वर्तते, भगवान् रामः मूर्छितः अहं रामावतारे यत् श्रूयताम्। तत्र वाल्मीकिना किं प्रोक्तं? तहौ सुनौ जस प्राकृत राजा, जस काछिए तस चाहिए, जस नाचिए तस चाहिए काछा। वस्तुतः भगवान भवान नित्य शुद्ध बुद्ध मुक्त परब्रह्म एव, किंतु इदानीं रामावतारे लीला नाट्यम कुर्वतः भवतां साधारण राजपुत्रवत् भवतां चेष्टा भवति, तर्हि एव भवता अहं अनुज्ञायते यत् अहम् अत्र स्थातुम् इच्छामि कानिचित् दिनानि यावत्। तो तत् सीतावियोग प्रसंगे भगवान रामः मूर्छितः उत्तररामचरित्रे। कः रामः आत्मनः रामावतारे इदानीं यदु हि सम्पूर्ण लीला मात्रे भगवान् स्वात्मानं स्वभावं न विस्मारयेत्। अहं भगवान् श्रीहरि साक्षात् राम परब्रह्म एव इदानीं राजपुत्रादिवत् तत्र राज्ये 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 स्थिताः राज्यं करोमि, यद्वा पितुः वचनात् राज्यं परित्यज्य अहं किं वनवासे स्थिता वनं वसामि इत्यादि इत्यादिषु प्रसक्तस्य रामस्य अपि आत्मनः ब्रह्मभावः कदानीमपि न विस्मर्यते। तयेव रामः अत्र यथा दुःखं परमेश्वरस्यापि दुःखम् उत्पादयति, परमेश्वरः तर्हि दुःखस्य स्पर्शः न भवितव्यम्। यदि राम लीलावत् स्वस्त्रिया विप्रलब्धः भगवान् रामः आत्मनः रामावतारत्वम् अपि विस्मारयति। कः रामः लक्ष्मणः पृच्छति भगवान् हे तात हे राम, सः ईदृशां मूर्छितः लीलावतारे रामावतारः चलति। तद् अत्र अहं रामोऽस्मि इदानीं यदा ये राम लीला इत्यादो भवति तदानीम् आत्मनः रामरूपम् अपि स भगवान् स रामः विस्मारयति। तो परमेश्वरस्य अपि यदि एवं विधः संकोचः तर्हि तस्य दुःखम् उत्पादयेदेव। परमेश्वरस्य ये पूर्वपक्ष एव एतावता अस्माभिः अस्य पूर्वपक्षस्य ब्रह्मणं क्रियते। स्वेच्छासम्बन्धेऽपि पावकस्य दाहकत्वं हि स्वभावः, अतः परमेश्वरस्य शरीरसम्बन्धो न युक्तः। तस्मादयं कश्चित् देवता विशेष एव इति पूर्वपक्षः। य एषोऽन्तरादित्ये हिरण्मयो पुरुषः दृश्यत दृश्यमानता
इति उक्त्या स्वाभाविकत्वावसायात् इति भावः। तथापि सर्वलोककामेश्वरत्व सर्वपापराहित्यादि धर्मैर अयं परमेश्वरो अवसीयत इत्याशंक्याम् उपसंहार व्याजेन निराकरोति। तस्माद् अयं कश्चित् देवता विशेष एव न तु परमेश्वरः इति पूर्वपक्ष न्यायः। ये पूर्वपक्ष सम्यक् अधिगतम् उपाध्याय शिवमणि जी स्वामी जी। त्रिपाठी जी पूर्वपक्षः यदि पूर्वपक्षः सम्यक् न ज्ञायते तर्हि उत्तरपक्षः कुतस्मात् ज्ञास्यते। जी जी यदि उत्तरपक्षः पूर्वपक्षः उभयो पक्षद्वयं पक्षतो व्यावर्तिते सति एव सिद्धान्तः स्थाप्यते सिद्धान्त्यते। नास्यादित्यमण्डलान्तर्गतस्य पुरुषस्य सर्वलोककामेश्वरत्वं श्रूयते किन्तु ये च अस्मात् पराञ्चो लोकाः तेषां च इष्टे देवकामानां च इति आदित्यमण्डलात् ऊर्ध्वं ये तु स्वर्गलोकादयो लोकाः ये च तत्रत्यानां देवतानां कामोपभोगः तदुभय ऐश्वर्यं श्रूयते तदपरिच्छिन्न अत्र आदित्यमण्डलान्तरवर्ती पुरुषः परमेश्वरः नास्ति। आदित्यमण्डलान्तरवर्ती पुरुषस्य एव सर्वलोककामेश्वरत्वं नास्ति किन्तु तेषां परतरः सूर्यमण्डल तत्र सूर्यमण्डलात् ऊर्ध्वं यथा सूर्यमण्डलात् ऊर्ध्वं क्रियते सूर्यमण्डलभेदिनो द्वावेतौ पुरुषौ लोके द्वाविमौ पुरुषौ लोके सूर्यमण्डलभेदिनो परिव्राड योगयुक्तात्मा रणे चाभिमुखो हतः। रणे अभिमुखः हतः क्षत्रियः योगयुक्तः परिव्राट ब्राह्मणः सूर्यमण्डलं भित्त्वा ते उत्तरोत्तरान् लोकान् प्राप्नुवन्ति यद्वा ते अर्थात् स्वमहिम्नि एव तेभ्यः अवस्थीयते। ये च तत्त्वज्ञानां देवानां कामभोगाः तदुभैश्वर्यं श्रूयते और ये पूर्वपक्षे वही तावता चलति। तत्परिचिन्न ऐश्वर्यश्रवणं जीव एव कर्माधीनं संकुचित ऐश्वर्यं संगच्छते न तो स्वाभाविक निरतिशैर्यैश्वर्ये परमेश्वरे। अच्छा तत्शेष मनुष्यादि लोकाम ऐश्वर्यम अर्थात सिद्ध्यति दुर्गाधिपत्योक्त्ये उक्त्या एव तत्शेष सीमाधिपत्यम अपि सर्वैश्वर्य परमेव इदं वाक्यम इति वाच्यम्। अत्र दुर्गाधिपति इत्यस्य दृष्टान्तः पुरा आगतः। दुर्गाधिपतिः भवति अपरः भवति सीमाधिपतिः। तो दुर्गाधिपतिः इति सीमाधिपति युक्ते सति दुर्गाधिपतेरपि ग्रहणं भवति। दुर्गाधिपतिरुक्ते सति केवलं दुर्गाधिपतिमात्रस्यैव ग्रहणं भवति। अस्य दृष्टान्तः पुरापि कस्मिंश्चित् प्रसङ्गे दत्तमासीत्। तो आदित्यपुरुषाणां दुर्गाधिपत्य उक्त्या एव तत्शेषसीमाधिपत्यम् अपि सर्वैश्वर्यपरम एव इदं वाक्यम् इति वाच्यम्। दुर्गाधिपतिः और सीमाधिपतिः दुर्गाधिपतिः सीमाधिपतिः दुर्गाधिपतिः एव शेषित्वात् तत्र सर्वैश्वर्यपरम् एव इदं वाक्यं वाच्यम्। दुर्गाधिपति उक्त्या सीमाधिपतिरविग्रहणं भवति इतिवत् तत्र सूर्यमण्डलान्तरवर्ती पुरुषस्य सूर्यमण्डलात् अतीतानां तत्र स्वर्गादिलोकानां यद्ग्रहणं भवति तद्वदेव इहापि ऊहनीयम्। आदित्यपुरुषप्रतिपादनानन्तरं हि य एषो अन्तरिक्षिणिपुरुषो दृश्यत इत्यादिना प्रतिपाद्यस्य ये च एतस्मादर्वाञ्चो लोकाः तेषां चेष्टे मनुष्यकामानां च इति विभज्य मण्डलाधस्तन मनुष्यादिलोककामेश्वरत्वं श्रूयते। तत् कथं तेन वाक्येन आदित्यपुरुषस्य सर्वैश्वर्यं सिद्ध्येत। न खलु राजकीययोः अनयोः अयं दुर्गाधिपतिः अयं तत्सीमाधिपतिरिति विभज्य कथने कस्यचित् दुर्गाधिपत्यवचनेन तस्यैव तत्समीये सीमाधिपत्यम् अपि सिद्ध्यते। तो यत् ये पूर्वपक्षेण प्रोक्तम् अर्थात् सर्वलोककामेश्वरत्वं यत् परमेश्वरादित्यमण्डलान्तरवर्ती पुरुषस्य निषिध्य
कश्चित् देवता एव आदित्यमण्डलान्तर्वर्ती आपरणखाग्रात् तपति हिरण्यवर्णः हिरण्यमयः इत्यादि अस्य पुरुषस्य कश्चित् जीव एव यद्वा देवताविशेष एव अभिप्रायः न तु परमेश्वरः इत्यस्य बोधबलकत्वेन सीमाधिपति इति उदाहरणं दीयते पूर्वपक्षे। दुर्गाधिपत्ये उक्त्येव तत्शेषसीमाधिपत्यम् अपि सर्वैश्वर्य अर्धपरम् एव इदं वाक्यम् इति न वाच्यम् इति वाच्यम्। तो तत्र न खलु राजकीययोः अनयोः अयं दुर्गाधिपति अयं तत्सीमाधिपतिर्विभज्य कथने कस्यचित् दुर्गाधिपत्यवचनेन तस्यैव तत्सीमाधिपत्यम् अपि सिद्ध्यति। दुर्गाधिपतिर्विराजकीयः सीमाधिपतिर्विराजकीयः। तो यदि कश्चित् सीमाधिपतिः कस्यचित् दुर्गाधिपत्यवचनेन तस्यैव तत्सीमाधिपत्यम् अपि न सिद्ध्यति। ननु तथापि सर्वपापराहित्यं श्रूयते एव तस्योदेति नाम स सर्वेभ्यः पापमभ्यः उदितः इति। अत्र उदयः सर्वेभ्यः पापमभ्यः उदितः तो तत् सर्वपापराहित्यं देवेषु संभवति यतोहि नह वै देवान् पापं गच्छति पुण्यमेव अमून् गच्छति इति श्रुतिः। देवेषु अपि अनादिभवसञ्चितानि प्रसुप्तानि पापानि सन्ति एव तेषां देवत्वदशायां तेषु फल अनारम्भकत्वमात्रं न हि देवान् इति श्रुत्यर्थम् उच्येत। तदा वाक्यस्यापि स एव अर्थो अस्तु इति वाच्यम्। तो एकस्तु य एषोक्षिणी पुरुषः अनेन वाक्येन तदनन्तरं ये चेत् एतस्मादर्वाञ्चो लोकाः अर्थात् मनुष्यादिलोकाः तेषां सर्वकामेश्वरत्वं यद्वा तस्य उदेति नाम स एव सर्वेभ्यः पापमभ्यो उदितः न च सर्वपापराहित्यं देवेषु संभवति। न वै देवान् पापं गच्छति पुण्यमेव अमून् गच्छति इति श्रुतेः। यदि देवेषु अपि अनादि भवसञ्चितानि प्रसुप्तानि पापानि सन्त्येव तेषां देवत्वदशायां तेषु फल अनारम्भकत्वमात्रं न हि वै देवान् इति श्रुत्यर्थम् उच्येत। तदा सर्वपापोदयं वाक्यस्यापि स एव अर्थो अस्तु इति वाच्यम्। यतो मोक्षशास्त्रे पाप्मशक्तः पुण्यस्यापि वाच्यम्। मोक्षशास्त्रे उपनिषद् ब्रह्मविद्या उपनिषद् तर्ह्येव उपनिषत्सु वर्तते मत्वा धीरो हर्षशोकौ जहाति। तत्र पाप्मापि ब्रह्मविद्या पातकानि पुण्यानि च विनाशयेत्। ब्रह्मविद्यया केवलं पातकानि एव न नश्यति। ये बाह्यचक्रार्चनादिकं कुर्वन्ति तेभ्यः पुण्यं जुहोमि स्वाहा पापं जुहोमि स्वाहा धर्मं जुहोमि स्वाहा अधर्मं जुहोमि स्वाहा तत्सर्वं तत्तेभ्यः हूयते। आत्मविमर्शादनौ सर्वं हूयते। केवलं पुण्यं चेत् तर्हि पुण्यलोकानाम् अपि बन्धनक हेतुत्वात् तेपि पुण्यवतां लोकां गमिष्यन्ति। महाभारतेऽपि उक्तिर्वर्तते अपुण्यपुण्यो परमे यम पुनर्भव निर्भराः शान्ता सन्यासिनो यान्ति तस्मै मोक्षात्मने नमः। पापशब्दस्य निष्ठफलत्वेन रूपेण क्वचित् जहल्लक्षणया पुण्यसाधारण्येऽपि पापमात्रे गृहीत शक्तिकस्य तस्य मोक्षशास्त्रेऽपि तत्साधारण्य नियमाभावात्। अच्छा, पाप्मा शब्दस्य अनिष्टफलत्वेन रूपेण क्वचित् अजहल्लक्षणया पुण्यसाधारणेऽपि पापमात्रे गृहीतशक्तिकस्य तस्य मोक्षशास्त्रेऽपि तत्साधारण्य नियमाभावात्। अन्यथा नैदं सेतुमहोरात्रे यत्र यत् न सुकृतं न दुष्कृतम् इति उपक्रम्य सर्वे पाप्मानो अतो तैर्धर्मम् अधर्मं च उभय सत्यानिर्ति त्यक्त्वा येन त्यजसि तत्यज। तत्र पुण्यस्यपि पाप्मावत् यथा ईशाभाष्ये लिखितं भगवता भाष्यकारेण परमात्मज्ञानं विना देवाप्यसुराः। परमात्मज्ञानं देवानां देवत्वहेतुं पुण्यम् असुराणाम् असुरत्वहेतु पाप्मा पाप पुण्य उभयोः अतीतत्वं भवति परमात्मज्ञानम्। अतएव परमात्मज्ञानं विना देवाप्यसुरा तस्य असुराप्य परमात्मज्ञानम् अवाप्य देवकल्पा भवन्ति।
तो अत्र शंका भवति, शंका न भवति पूर्वपक्षेण अत्र एवं कृतं कि पाप्मशब्दस्य अनिष्टफलरूपत्वेन रूपेण क्वचित् अजहद्लक्षणया पुण्यसाधारण्येऽपि पापमात्रे गृहीतशक्तिकस्य पुण्य यद्यपि पाप्मशब्दस्य अनिष्टफलत्वेन तत्र पुण्यसाधारण्येऽपि मात्रे पापमात्रे शक्तिकस्य तस्य मोक्षशास्त्रेऽपि तत् साधारण्यनियमाभावात् मोक्षशास्त्रेऽपि तस्य साधारण्यनियमाभावः न भवति इति आक्षिप्यते। अन्यथा नैतं सेतुमहोरात्रे तरतो न जरा न मृत्युर्न शोको न सुकृतं न दुष्कृतं सर्वे पाप्मानो अतो निवर्तन्त इति प्रकृतेषु अजरा मृत्युशोक सुकृतदुष्कृतेषु अविशेषेण पापशब्दस्य प्रयुक्ततया अन्यत्रापि तावत् साधारण्य प्रसंगात् न चेष्टापत्तिः तत्र पाप्मनामपि पुण्यस्यपि पापवत् यद्वा पाप इति शब्देन पुण्यस्य विग्रहणं भवति तत् न स्वीक्रियते वादिना न चेष्टापत्तिः तस्मिन्नेव प्रकरणे एष अपहत पाप्मा एष आत्मा अपहत पाप्मा विजरो मृत्युः विशोक इति सत्यपि पाप्मशब्दे जरामृत्युशोकानां पृथक् ग्रहणम्। तो साधु अत्र मोक्षशास्त्रे इति वचनस्य का गतिः स्यात्? केवल मोक्षशास्त्रे एव पाप्मा पुण्ययोः पुण्यस्यापि पापसदृशम् एव बन्धहेतुत्वात् तत्र यथा सुखसंगेन बध्नाति गुणत्रय भावयोगे भगवता प्रोक्तं ज्ञानसंगेन बध्नाति सुखसंगेन चानघ उभयोः रजोगुणस्य तमोगुणस्यापि बन्धनहेतुकत्वात् सतोगुणस्यापि बन्धनहेतुत्वात् तो सुखसंगेन बध्नाति और ज्ञानसंगेन चानघ तो ज्ञान संगेन सुख संगेन अपि बंधन हेतुत्वात् बंधन हेतुत्व सामान्यं यावत् सदोगुणस्यापि वर्तते एवमेव इहापि पाप्मनः पुण्यस्यपि कर्मफल उपरम प्रतीपत्वात् कर्मफलयोः तारतम्यस्य विच्छेद विच्छेद प्रतीपत्वात् विच्छेदे प्रतीपत्वात् तेषाम् उपरतेः व्यवधायकत्वात् पुण्यस्यपि पाप्मना अपि पुण्यानामपि पापतुल्यत्वम् एव तत्र जहद सामान्यत्वात् बंधन हेतुत्व यद्वा कर्मफल हेतुत्व सामान्यात् पाप्मना अपि मोक्षशास्त्रे इति अत्र विशिष्टम्। तो अस्तु वा मोक्षशास्त्रे सर्वत्र पाप्मशब्दः पुण्यसाधारणः तथापि अत्र न संगतिः तत्र नासंगतिः अत्र अस्य संगतिः न भवति तथापि अत्र नासंगतिः न संगति इति पाठः समीचीनं न असंगतिः इति तु संगतिरेव। क्यों जी शिवम मणि जी? जी स्वामी चरण। तथापि अत्र न असंगतिः अर्थात संगतिरेव न यद्द्वयेन उभयोः निषेधः एव तावत् भवति। जी तो न असंगतिः इति विच्छेदः समीचीनं न प्रतीयते। जी स्वामी चरण। न संगतिः इति एवं अस्य केनचित् शोधकर्तृणा लिखितम् अस्य काचन दुर्लभा त्रुटि प्रतिः प्राप्ता मातृकाः ता मातृकाः एभ्यः किं भवति दीमक इत्यादिभिः बहु भक्षितम् आसीत् सर्वम् अस्पष्टम् आसीत् तद्विद्वद्भिः एवं तत्र स्वपार्श्वात् अपि बहु अस्मिन् न्यस्तम् पुण्यसाधारणः तथापि अत्र नासंगतिः तथापि अत्र न संगतिः कल्पान्ते मुक्तिं प्राप्स्यताम् हिरण्यगर्भादीनां ब्रह्मसाक्षात्कारवत्वेन तन्निर्धूतसकलपुण्यपापपञ्जराणां प्रालब्धमात्रानुवृत्तिवतां पुण्यपापात्वाभिप्रायेण सर्वपापोदितत्व व्यपदेशार्हत्वात् वस्तुतस्सु तद्व्यपदेशः परमेश्वर एव न संगच्छते। पुण्यपाप तत्र परमेश्वरः कथं सर्वपापोदितत्वं पाप्मनः स्वाच्छादकाद् उदगमनं प्राकृताद् आच्छादितस्य घटते मेघमण्डलात् उदितत्वमिव मेघमण्डलाच्छादितस्य चन्द्रस्य न कदाचिदपि परमेश्वरः पापाच्छादित इष्यते।
तो ये पाप्मना उदितः तच्च परमेश्वर विषये न घटत। अतः प्राक् प्राक् पापाच्छादन पिहितस्वभावेन ब्रह्म साक्षात्कार निर्धूत सकल तदाच्छादनेषु हिरण्यगर्भादिषु एव तस्यापि स्वारस्यं प्रतिपद्यामहे। अतः प्राक् पापाच्छादन विहित स्वभावेषु हिरण्य ब्रह्म साक्षात्कार निर्धूत सकलाच्छादनेषु हिरण्यगर्भादिषु अपि हिरण्यगर्भादिषु एव तस्यापि स्वारस्यं न प्रतिपद्यामहे। ननु ननु आदित्य पुरुषस्य उदितिः नाम विधानात् निर्वचन तद्वेदन फल कथनानन्तरं तस्यर्ग च नाम च घेषणौ तस्मात् उद्गीत तस्मात् एव उद्गीत एतस्य हि गाथा इति ऋक्साममयोः तद्गानरूप तस्मादेव हेतोरुद्गीत भक्तेरुद्गीत संज्ञावत्वं तद्गायत इति ऋत्विज उद्गातुः उद्गात्रिसंज्ञा च इति श्रूयते। ऋत्विजानाम् उद्गात्रिसंज्ञा अपि श्रूयते। अत्र यस्य अन्यथा विसमाधानं भवति ऋजध्युडः सामगीयते। तो ऋत्विज उद्गात्रिसंज्ञा संज्ञावत्वं श्रूयते। यस्य बृहदारण्यके यस्य वर्तते सोमश्रवा गामाहर, तत्र सोमश्रवा सामश्रवा नाम याज्ञवल्क्यस्य ऋषिः कश्चित् शिष्यः आसीत्। तो याज्ञवल्क्यः स्वयं यजुर्वेदीयः ससामश्रवः, यतो हि सामः ऋचध्युडः गीयते, अतएव ऋचध्युडः साम गीयते इति वचनात् ससामश्रवः सामवेदी सन् ससामश्रवा शिष्यः ऋग्वेदे पारंगतः, यजुर्वेदे पारंगतः और भंग्या सामवेदः तो स्वतः एव पारंगतः। अतएव ऋत्विज तद्गायकस्य ऋत्विज उद्गात्री संज्ञावत्वं च इति श्रूयते। तत् सोम इंद्रादि देवता विषय स्तोत्रीय ऋग्साम गेयत्वं सर्वात्मनि ब्रह्मणि उपपद्यते न तु अन्यत्र इति चेत् न। अत्र यत् एभ्यः हेतुरुद्गीत भक्तिः उद्गीत संज्ञावत्वं गायकस्य ऋत्विजः उद्गात्र संज्ञा यद्भवति, एवमेव इहापि सोम इंद्रादिदेवता विषय स्तोत्रीय ऋक्सामगेयत्वं सर्वात्मनि ब्रह्मणि उपपद्यते न तु अन्यत्र इति अत्र देवसहस्र आदित्यमण्डलान्तरवर्ती पुरुषस्य हिरण्यगर्भः यद्वा कश्चित् देवता विशेषत्व पक्षे यदि युक्तिः दीयते, उदाहरणं दीयते, तन्न तस्य ब्रह्मणि अपि अनवच्छिन्न पराहं भावत्वेन उपपादनं कार्यं न तु सोम इंद्रादि देवता रूप जीवा भेदेन। ब्रह्म तदवत्वं तु ब्रह्मज्ञान विगलित परिचिन्न देहाभिमानी पराहं भाववती हिरण्यगर्भादौ उत्पद्यते। तदवत्वं सोम इंद्रादि देवता रूप जीवा भेदेन तदवत्वं ब्रह्मज्ञान विगलित परिच्छिन्न देहाभिमानी पराहं भाववती हिरण्यगर्भादौ अपि उपपद्यते। भागवते तु नाभ्यपश्यत कर्मधिः इत्यत्र यदानीं सनकादिभ्यः हिरण्यगर्भं पति ब्रह्माणं प्रति किमपि पृच्छ्यते चित्तविषये योगविषये परमार्थरहस्यं, तदानीं कर्मधी हिरण्यगर्भः नाभ्यपश्यत समाधातुं न शक्नोत। तदानीं तेभ्यः भगवान् नारायणः हंसरूपेण आहूतः, हंसरूपेण भगवान् नारायणः अवतीर्य सनकादीनां शङ्कां निवारितवान्। एकस्मिन् स्कन्धे वर्तते, द्वादशमे एकादशमे श्रीमद्भागवते द्वादशमे स्कन्धे। जी तो ब्रह्मज्ञान विगलित परिचिन्न देहाभिमानी स एव हिरण्यगर्भः यदानीं ब्रह्मणा यद्वा भगवतः सकाशात् ब्रह्मज्ञानम् अवाप्य तस्य यदानीं हिरण्यगर्भभावम् अपि यदानीं विगलति,
पराहं भावे यदानीं स अवस्थितः तदानीं तदवत्वम् अर्थात् पुण्यपापादिराहित्यं तस्य भवति। वास्तवसर्वात्म्याभावात् अनुपपत्तौ अपि अभिमानिक आभिमानिक पराहं भाव विषयतामात्रेण कथञ्चित् उपपादनीयम्। उपक्रमोपसंहारगत साधारण विग्रहवत्व परिचिन्न ऐश्वर्य लिंगानुरोधात् अपरिचिन्न ग्रहवत्व अपरिचिन्न ऐश्वर्य लिंगानुरोधात् कस्य ब्रह्मणः ब्रह्मशब्दः अथातो ब्रह्म जिज्ञासा प्रथमे सूत्रे श्रीकण्ठभाष्येन अपरिचिन्नत्वम् और ऐश्वर्यवत्वम् इति लिंगैः ब्रह्म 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 पदं व्याख्यातम्। तत्र अपरिचिन्न ऐश्वर्यलिंगानुरोधात् पूर्वाधिकरण विषयवाक्य इव अत्र मध्यगत बहुप्रमाण विरोधा भावात् तस्माद् अयमादित्यमण्डलान्तरवर्तित्वेन श्रुतिस्मृतिशुद्धो प्रसिद्धो हिरण्यगर्भः स्यात्। ये उत्तरपक्षः अर्यमणे चरुं निर्वपेत स्वर्गकामः इति इष्टविधौ असौ वा आदित्यो अर्यमा इत्यादित्यरूपेण व्याख्यातस्य अर्यमणः तदिष्ट्य इष्ट्यानुवाक्याम् अर्यमायाति वृषभस्तु स्तुविष्मान् दाता वसूनां पुरुहूतो अर्हन् सहस्राक्षो गोत्रभिद्वज्रबाहुरस्मासु देवो द्रविणं दधातु इति इन्द्ररूपतया प्रतिपादनात् इन्द्रो वा स्यात् मण्डलाभिमानित्वेन प्रसिद्धत्वात् ताभ्याम् अन्य आदित्यो वा स्यात् सर्वथा परब्रह्मव्यतिरेको यः कश्चित् देवताविशेष एव अयम् इति अन्तरिति सौत्रपदेन मण्डलान्तरवर्ति पुरुषः पक्षो निर्दिष्टः। अन्तरिति सौत्रपदेन अन्तस्तद्धर्मोपदेशात् तस्मिन् सूत्रे मण्डलान्तरवर्ति पुरुषः पक्षो निर्दिष्टः इति अत्र तत्रानुषङ्गलब्धं साध्यं दर्शयति परमेश्वर इति तद्धर्मोपदेशादित्यत्र बहुवचनान्त समासेन धर्मबाहुल्यं विवक्षितम् इत्याह तद्धर्माणाम् इति। स एष ननु छन्दोग्यश्रुतिः इह उदाहृता तत्र स एष सर्वेषां लोकानाम् ईष्टे सर्वेषां कामानाम् इति सर्वलोककामैश्वर्यं न श्रूयते किन्तु ये च एतस्मात् पराञ्चो लोकास्तेषां चेष्टे देवकामानां च यदि कतिपयलोक ऐश्वर्य कामैश्वर्यं श्रूयते तत्तु परिचिन्नैश्वर्याधिकारिक देवता विशेषलिंगं परमेश्वर साध्यं विरुद्धमेव। अतएव इदं लिंगं पूर्वपक्षसाधकत्वेन उदाहृतं शाङ्करभाष्ये। शाङ्करभाष्ये एकस्तु अत्र पूर्वपक्ष ये लिंगम नाम ये कतिपय लोक कामैश्वर्यं तत्र सर्वलोककामैश्वर्यं श्रूयते तत्र एतस्मात् पराञ्चो लोकाः तेषां चेष्टे देवकाम एतेषां पराञ्चो लोकाः सूर्यमण्डलं भित्वा ये महर्जनः तपः सत्यं लोक इत्यादयः ब्रह्म प्राजापत्यलोक यद्वा ब्रह्मलोक इति ब्रह्मलोकपर्यन्तानां तत्र सर्वलोककामैश्वर्यम् इति पदेन सूच्यते। किन्तु अत्र शाङ्करभाष्ये यद्यपि एवं सूच्यते अतएव इदं लिङ्गं पूर्वपक्षसाधकत्वेन उदाहृतं शाङ्करभाष्ये। लिङ्गं सर्वलोककामैश्वर्यम् इति लिङ्गं पूर्वपक्षत्वेन उदाहृतम्। अक्ष्यादित्यपुरुषयोरैक्यं सिद्धं कृत्वा ततः सिद्धस्य सर्वलोककामेश्वरत्वस्य अनुवादरूपम् इदं भाष्यं न तु श्रुतिवाक्योदाहरणरूपम्। यदि अक्ष्यादि तत्र अन्यत्र पुरुषो विद्यासु सर्वव्यापकः पुरुषः दक्षिणे अक्षिणि सर्वाधिकम् उपलभ्यते अतएव यशोक्षिणि पुरुषः दृश्यते इत्यादिवत् सूर्यमण्डलान्तर्गत पुरुषस्य तेनैव ऐक्यं विधाय एवं प्रोक्तम्। सर्वलोककामेश्वरस्य निवादरूपम् इदं भाष्यं न तु श्रुतिवाक्योदाहरणरूपम्। शाङ्करभाष्ये यत् पूर्वपक्षसाधकत्वेन यदुदाहृतं तत्र अक्ष्यादिपुरुषयोरैक्यं सिद्धं कृत्वा साधयित्वा
तत्सिद्धस्य सर्वलोककामेश्वरत्व विवेक्षया ये पूर्व पक्ष साधकत्वेन ये लिंगम उदाहरित ततः सिद्ध सर्वलोक कामेश्वर ततः ततः सिद्धस्य सर्वलोक कामेश्वरस्य अनुवाद रूपम इदं भाष्यम न तो शुद्ध वाक्योदाहरण रूपम ऐक्ये ही तयोर्विभज्य उक्तम आदित्य मंडलोपरितन लोक कामेश्वरा अधस्तन लोक कामेश्वरत्वं च एकधर्मित्वं एकधर्मिकं तत् सर्वलोक कामेश्वरत्वं पर्यव सर्वलोक तथा अधस्तनीयानां मनुष्यादिलोकानाम् अपि कामेश्वर्यत्वं सूच्यते वयथापि आदित्यमण्डलस्थस्य एव अयं मक्षिस्थोऽपि तद् यत् यत् सत्यमसौ वा स आदित्यो य एष एतस्मिन् मण्डले पुरुषोः यश्चायं दक्षिणयक्षणपुरुषः आदित्यश्चक्षुर्भूत्वा प्राविशद इत्यादि श्रुतिषु हिरण्यगर्भाधिरूपस्य मण्डलाधिष्ठातुः य आदित्ये तिष्ठन्नादित्यादन्तरो यश्चक्षुषि तिष्ठन् चक्षुषो अन्तर इत्यादि श्रुतिषु परमेश्वरस्य च अक्षादित्ययोर ऐक्यावसायात् इह च नामरूपैक्येन अधिदैवतमन्तरादित्ये अध्यात्मन्तरक्षिणी च मण्डलाभिमानी पुरुषस्य परमेश्वरस्य च उभयत्र अपि एकस्यैव उपासना विधानप्रतीतेश्च न च आदित्यपुरुषस्य नामरूपादि उपदेशानन्तरं य एषो अन्तरक्षिणिपुरुषो दृश्यत इत्युपक्रम्य तस्य एतस्य तदैव रूपं यदमुष्य रूपं यावौ अमुष्य गेषणौ तौ गेषणौ तन्नाम इत्यादि आदित्य रूप आदित्यपुरुष नामादीनाम् अक्षिपुरुषे अतिदेशात् तयोर्भेदः प्रतीयते अभेदे अधिदेशा अनपेक्षणात् इति शङ्कनीयम् किं न शङ्कनीयम् आदित्यपुरुषस्य नामरूपादि उपदेशानन्तरं यतो एषो अन्तरक्षिणिपुरुषः दृश्यते इत्यादि आरभ्य एतस्य तदैव रूपं यदमुष्य रूपं याव अमुष्य गेष्णौ तौ गेषणौ तन्नामेति गेषणौ ऋक्च गेषणौ गातुम् इच्छा गेषणा इति छन्दसः प्रयोगः प्रतीयते तो तन्नाम इति आदित्यपुरुषनामादीनाम् अक्षिपुरुषे अतिदेशात् तयोर्भेदः प्रतीयते अभेदे अतिदेशा अनपेक्षणा अभेदे अतिदेश अनपेक्षणादिति न शङ्कनीयं नाम्नः स्थानविशेष विधिविशिष्ट वाचित्व शङ्कया रूपस्य ऐच्छिकस्य प्रतिस्थानं भेदशङ्कया च अतिदेशोपपत्तेः अतिदेशः कदानीं भवति यदानीं स्थानविशेषस्य विशिष्टस्य वाचकत्व शङ्कया रूपस्य ऐच्छिकस्य प्रतिस्थान भेदशङ्कया अतिदेशः संभवति दृश्यते हि तद् यत् सत्यमसौ स आदित्य इति उपक्रान्तस्य हिरण्यगर्भस्य मण्डले अक्षिणी च स्थानविशेष विशिष्ट वाचित्वेन भिन्ने अहरहमिति रामनि दृश्येते तद्वद्रूपस्यापि स्थानभेदेन भेदशङ्कया य एष तस्मिन् मण्डले पुरुषः तस्य भूरिति शिरः इत्यादिना क्वचित् उपदिष्टस्य योऽयं दक्षिणेक्षणपुरुषः तस्य भूरिति शिरः इत्यादि नाम इत्यादिना अन्यत्र अपि उपदेशः श्रवणं क्यों शिवं मुनि जी स्वामी चरण एवं च मण्डलाभिमानिनः तदन्तर्यामिणश्च अक्ष्यादित्ययोर अनुगतत्वम् इह तयोः अन्यतरस्य अक्षिणी आदित्ये च एकस्येव प्रतिपाद्यत्वं च अन्तर्याम्याधिकरण सत्यविद्याधिकरण पर्यालोचनालभ्यं समानमेव पूर्वपक्ष सिद्धान्तयोः तो पूर्वपक्षस्य उपोद्बलकत्वेन यत् शाङ्करभाष्ये यत् लिखितं तदत्र न स्वीकृतम् किन्तु शरीरश्रवणात् सत्यविद्यायामेव अत्रापि
अधिकारिकपुरुषः प्रतिपाद्यो न तु परमेश्वरः इति पूर्वपक्षिणो विवादः। तत्र इदम् उच्यते। एतावता पूर्वपक्षः। पूर्वपक्षिणः विवादः और पूर्वपक्ष सिद्धान्तयोः समानमेव। पूर्वपक्षिणः विवादः अत्र इदम् उच्यते। स्थानविशेषेण एकस्य उपासनार्थं विभज्य प्रतिपद्यमानम् ऊर्ध्वाधरलोककामेश्वरत्वं सर्वलोककामेश्वरत्वरूपं पर्यवस्यति। ये सर्वलोक इति उक्ते सति ऊर्ध्वानामेव कामेश्वरत्वं न सिद्ध्यति। अधस्तनीयानां मनुष्यादिलोकानाम् अपि कामेश्वरत्वं यतो हि कामेश्वरत्वं सर्वलोककामेश्वरत्वं कामेश्वरत्वरूपं पर्यवस्यति। तत्तु परमेश्वरे एव संगच्छत। सर्वलोककामेश्वरत्वं हिरण्यगर्भादीनां न सिद्ध्यति। कस्यचित् देवताविशेषस्य तु नास्ति एव कथा। अत्र सर्वलोककामेश्वरत्वरूपं पर्यवसति परमेश्वर एव संगच्छत इति एवम् अर्थतः फलितलिङ्गम् अभिप्रेत्य एव शङ्करभाष्येऽपि सिद्धान्ते लोककामेशितृत्वम् अपि निरङ्कुशं श्रूयमाणं परमेश्वरं गमयति इति उक्तं। तस्माद् इह न काचिद् अनुपपत्तिः। एतावता किं साधितं? हिरण्यगर्भ आदित्यमण्डलान्तर्वर्ति पुरुषः परमेश्वर एव, न तु हिरण्यगर्भः, न तु कश्चित् देवता विशेषः। इदानीं सर्वेभ्यः पापमभ्यः उदेति अस्य विचारः क्रियते। सर्वेभ्यः पापमभ्यः उदितः इत्यादिना प्रतिपादिताः सर्वलोककामेश्वरत्व सर्वपापराहित्यादयो सद्धर्माः हि पारमेश्वराः। एको हि रुद्रो न तृतीयाय तस्थो य इमान् लोकान् ईशत ईशनीभिः। एको बहूनां यो विदधाति कामान् इत्यादि श्रवणात्। अत्र सर्वपापमभ्यः उदितः अस्य वाक्यस्य मुख्यार्थः सर्वपापात् सर्वस्माद् पापाद् उद्गमनरूपो देवेष्वपि न सम्मति न देवान् वै पापं गच्छेत इत्यादि वचनात्। न हि कश्चिदपि जीवो नीडे स्थिते तस्मात् शकुन्त इव पापपञ्जरे स्थिते तस्मादपादानात् ऊर्ध्वं गच्छति। तस्मात् यथा कुतश्चित् अपादानात् तं विहाय उदगत सर्वात्मना तत्सम्बन्धरहितो भवति। एवं वयं सर्वपाप्मना पापसम्बन्धरहितः इत्ययमर्थो लक्षणया प्रतिपाद्यते। अन्यत्र हि परमेश्वरे पापसम्बन्धराहित्यवचनानि यथा कथञ्चित् लाक्षणिकानि एव दृश्यन्ते। यथा वा एष आत्मा अपहत पाप्मा सर्वे पाप्मानो अतो निवर्तन्त इत्यादि। असंकुचित सकल पापराहित्यं तु परमेश्वर एव संभवति नाधिकारिक पुरुषेषु। आधिकारिकेषु अपि पुरुषेषु पापराहित्यं न संभवति। अतः सर्वलोककामेश्वरः यथा सर्वलोककामेश्वरत्वं यथा साधितम् एवमेव सर्वपाप्मभ्यः उदितः सर्वेभ्यः पाप्मभ्यः उदितः इत्यपि अनया एव रीत्या साधितुं शक्यते। न तु पापराहित्यम् इति परमेश्वरं लिङ्गम् इति भावः। अपि च आदित्यपुरुषस्य ऋक्सामगेष्णत्वादि वचनेन अक्षिपुरुषस्य तद्य इमे वीणायां गायन्ति एतं वै गायन्ति इति लौकिकगानविषयत्ववत् च वचनेन सैव ऋक्साम तदुक्तं तद्यजुस्तेति साक्षात् सर्वात्म्यवचनेन इथनसनयः इत्यत्र श्रुतिः वर्तते। गायन्ति एतं ते गायन्ति इति लौकिकगानविषयत्ववचनेन सैव ऋक्साम यदुक्तं तदुक्तं तद्यजुस्तद्ब्रह्म इति साक्षात् सार्वात्म्यवचनेन च बहुशो अवगम्यमानं सार्वात्म्यम् अपि परमेश्वरलिङ्गम्। न तदाभिमानी आभिमानिकत्वेन ततो अन्यत्र नेतुं युक्तम्। इह अन्यत्र उपक्रमोपसंहार ऐकरूप्य असिद्धेः। यदि अपहत पाप्मः पाप्मभ्यः उदितः एनं वचनं
द्वितीयं सर्वकाम कामेश्वर्यत्वं, तृतीयवचनम् आसीत् तत्र आदित्यपुरुषस्य ऋग्सामगेषणत्वादिवचनम्, अर्थात ऋग्सामगेषणत्वादिवचनं तत्र आदित्ये उद्गीत उपासना इत्यत्र ऋक्सामगेषणत्वादिवचनं भवति। ये च एतस्मादित्यादि उपसंहारस्य परिच्छिन्नैश्वर्यविषयत्वाभावात्, एतस्माद् इति उपसंहारस्य यदि एवं न स्यात् तो ये च एतस्मादिति उपसंहारः और परिच्छिन्न ऐश्वर्य विषयत्वाभावात्, कर परिच्छिन्न ऐश्वर्यम् अपि नास्ति और आदित्य ये च एतस्मादादित्यात् इत्यपि इति उपसंहारवचनात् तत्र उपक्रम उपसंहारवचनयोः ऐक्यविवेक्षया उपक्रमगत साधारणत्व विग्रहत्ववतोर् ब्रह्मणि अपि संभवेन अन्यथापि सिद्धतायाः अपि वक्ष्यमाणत्वात्। तदेतद् सार्वात्म्य तत्समर्पकवचनजातं च आदिशब्दाभ्यां गृहीतं संगृहीतं ननु सर्वलोककामेश्वरत्वादीनां परमेश्वरधर्मत्वं क्व सम्प्रतिपन्नं येन तेषां तद्धर्मोपदेशात् इति सूत्रे परमेश्वरधर्मत्वेन सिद्धवद् उपादानम् उपपद्येत इति आशंकायां तत् संप्रतिपत्तिस्थानम् उदाहरति एको हि रुद्र। तो संप्रतिपन्नम ये अस्य एको हि ये एको ये नहीं तद्धर्मोपदेशात् अस्मिन् सूत्रे अन्तस्तद्धर्मोपदेशात् तद्धर्मोपदेशात् इत्यत्र परमेश्वरधर्मत्वं सर्वलोककामेश्वरत्वादिधर्माणाम् अत्र सर्वलोककामेश्वरत्वं पाप्मना उदितम् और तृतीयं किमासीत् सर्वपाप्मरहितम् और ऋक्सामगेष्णत्वादि ऋक्सामगेष्णत्वम्। तो येषां धर्माणां परमेश्वरधर्मे क्व सम्प्रतिपत्तिः कुत्र लिखितं कुत्रतः येषां समन्वयः विहितं येन तद्धर्मोपदेशात् तस्मिन् सूत्रे परमेश्वरधर्मत्वेन उपादानम् उपपद्येत इति आशंकायां तत्सम्प्रतिपत्तिस्थानम् उदाहरति एको हि रुद्रो न द्वितीयाय तस्थुः य इमान् लोकान् ईशत ईशनीभिः। सर्वकामेश्वरत्वम् इति अस्य उपोद्बलकत्वेन एका श्रुतिः दीयते। अस्योपोद्बलकत्वेन कृता श्रुतिः दीयते विपो रुद्रः न द्वितीयाय तस्थुः यह स लोकान् ईशते ईशनीभिः। लोकान् ईशते ईशनीभिः सर्वलोककामेश्वरत्वम् अनेन श्वेताश्वतरश्रुतिवचनेन सम्प्रतिपद्यते। तो बोलो जी जी स्वामी। अस्य शास्त्रार्थः श्वः चलिष्यति। ये अनेन सूत्रेण एकः रुद्रायनितीयाय तस्थो य लोकान् ईशति ईशनीभिः अनेन सर्वलोककामेश्वरत्वम्। द्वितीयं किम् आसीत् सर्वपाप्मभ्यः उदितत्वम् और तृतीयं ऋक्साम यजुः गेषणत्वम् इति एभ्यः इति कथं सिद्ध्यन्ति और सर्वलोककामेश्वरत्वं परमेश्वरे कथं सम्प्रतिपद्ये धर्माणाम् अस्मिन् अन्तः तद्धर्मोपदेशात् इत्यत्र तद्धर्मोपदेशात् इत्यस्मिन् इत्यनेन श्रुतिवचांसि वचनानि कथं समन्वीयन्ते इत्यस्य शास्त्रार्थः श्वः विचारयिष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने सच्चिदानन्दरूपाय शिवाय परमात्मे ओम नमः शिवाय सततं सकृत्य विधायिनी पञ्चकृत्य विधायिने चिदाचिदानन्दवादी परमात्माववाद। अच्छा जी। ब्रह्मन्ते स्वामित्रणा नारायण आचार्य आचार्य कवि नारायण भगवान अद्य रामसलाई महाभागान् सम्प्राप्ताः। जी गुरवः क्वचित् व्यापृताः सन्ति स्वामित्रणा प्रणम्यन्ते स्वामित्रणा।
नारायण नारायण।